सार्थ श्री सुत्तम श्री गणेशाय नमः. श्री महालक्ष्मी नमः. हरि ओम. हिरण्यवर्णान् हरिणीं सुवर्णरथस्रजां चंद्रान् हिरण्मयीं लक्ष्मीं जातवेदो मावः. ॐ तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यान् हिरण्यं विन्दयन् गामश्वन् पुरुषानम्. ॐ अश्वपूर्वान् रथमद्यान् हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवेशेर्मार्देवी दुषिताम्. ॐ कांसोऽस्मितान् हिरण्यप्राकारामार्द्राज्वलन्तीं तृप्तान्तपरिन्तीं पद्मे स्थितान् पद्मवर्णान् तां योपवेश्यम्. ॐ चन्द्रान् प्रभासाय साज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तान् पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेन शतान् त्वां दृणे. ॐ आदित्यवर्णे तपसोदि जातो वनस्पतिस्तव वृक्षोऽथ बिल्व तस्य फलानि तपसानुदन्तु मायान्तराच्च भार्या लक्ष्मीः. ॐ उपेतु मां देवसखकीर्तिच्च मणिना सह प्रादुर्भूतो सुराश्यस्मिन् कीर्तिं वृद्धिं ददातु मे. ॐ शुक्तिपाशामलां ज्येष्ठां लक्ष्मीं नाशाम्यहम् अभूतिं समृद्धिं स सर्वान् निर्दुमे गृहात्. ॐ गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्गर्षिणीं ईश्वरीं सर्वभूतानां तां योपवेश्यम्. ॐ मनसः काममाकुतिं वाच सत्तमसीमहि पशूनां रूपमन्नस्य महिषशैतानिशः. ॐ कर्दमेन प्रसाभूता मयि सम्भव कर्दम श्रियन्वासे मे कुले महान्तरं पद्ममालिनीम्. ॐ आपसृजन्तु स्निग्धानि चिक्लितवसमे गृहे निचदेवीन्मान्तरं श्रियन्वासे मे कुले. ॐ आर्द्रान् पुष्करिणीं पुष्टिं पिङ्गलान् पद्ममालिनीं चन्द्रान् हिरण्मयीं लक्ष्मीं जातवेदो माव. ॐ आर्द्रान् यः करिणीं यष्टीं सुवर्णान् हेममालिनीं सूर्यान् हिरण्मयीं लक्ष्मीं जातवेदो मावः. ॐ तामावः जातवेदो लक्ष्मीमनपगामिनीं यस्यान् हिरण्यं प्रभूतं गावो दास्यो श्वान् विन्देयन् पुरुषानहम्. ॐ यः शुचः प्रयतो भूत्वा जुयादाजमन्वहं श्रियसुत्तन् पंचदशं च श्रीकामः सततं जपेत. जय श्री महालक्ष्मी.